त्रिदलम् त्रिगुणाकारम् त्रिनेत्रञ्च त्रिधायुधम् त्रिजन्म पापसंहारम् एक बिल्बम् शिवार्पणम् त्रिशाकै बिल्बपत्रैश्च अच्चिदैः कोमलैः शुभै तव पूजाम् करिष्यामि एक शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतकोटयः काञ्चनं क्षीरदानेन एकबिल्वं शिवार्पणम् च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तम् हौस्यानि देवेश एकबिल्बं शिवार्पणम् रामलिङ्ग प्रतिष्ठा च वैवाहिक कृतं तथा तटाकानि च सन्धानम् एक बिल्वं शिवार्पणम् अखण्ड च आयुधम् शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वम् शिवार्पणम् उमया सह देवेश नन्दि वाहनमेव च बस्मलेपर सर्वाङ्गम् एकबिल्बम् शिवार्पणम् सालग्रामेण विप्राणाम् तटाकम् दश यज्ञ कोटिसहस्रश्च एक बिल्बम् शिवार्पणम् दन्ति कोटिसहस्रेषु अश्वमेधश तक्रतौ कोटि कन्या महादानम् एक बिल्वम् शिवार्पणम् बिल्वाणाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोरपाप एक बिल्बम् शिवार्पणम् सहस्रवेद पाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्बम् शिवार्पणम् अन्नदान सहस्रेषु सहस्रोपनयनम् तथा अनेकजन्म पापानि शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पटे शिवसन्निधौ सन्निधौ शिवलोकमवाप्नोति एक शिवार्पणम्